ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवं तौष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते तुदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे वयं ऋभऋम्भहिंसायां गुभगुम्भग्रन्थे उभुम्भपूरणे शुभशुम्भशोभार्थे द्रुभिग्रन्थे तृतीयहिंसाश्रन्थनयोः विधविधाने जुडगतौ अत्र जुन इत्यपि केचन पठन्ति मृडसुखने पृड च नाम पृड इत्यपि सुखने भवति पृणप्रीणने वृण इत्यपि पृणप्रीणने वृण इत्यपि प्रीणने भवति मृणहिंसायां तुणकौटिल्ये पुणकर्मणि शुभे मुणप्रतिज्ञाने कुणशब्दोपकरणयोः शुनगतौ द्रुणहिंसागतिकौटिल्येषु गुणघूर्णभ्रमणे इति एतावन्तः धातवः अस्माभिः तत्र गते पाठे पठिताः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तृतीयहिंसाग्रन्थनयोः ईदितकरणं श्वीदितो निष्ठायाम् इति निषेधार्थं यद्यप्यस्य वेट्कत्वान्निष्ठायाम् इण्निषेधः सिद्ध्यति तथापि यस्य विभाषा इत्यस्य अनित्यतां नैव क्षन्तव्यः। अहं तु तत्त्वबोधिन्यां प्रविष्टः नैव इत्थं बालमनोरमायामपि इतः तृतीयहिंसाशन्थनयोः इति शन्थनं विस्रंसनं चिरतरीत्यादिसुगमम् अथास्य योक्तं विच्युतेत् इत्याश्वलायनः विस्रंसयेदित्यर्थः उपसर्गवशात् यजमानो मेखलां विच्युतते इत्यापस्तम्भसूत्रे तु तं आर्षः इति तत्र एतावन्तः विषयाः अस्माभिः गते पाठे पठिताः। व्याख्यायाः एतावान् भागः स्पृष्टः। ततः तत्र एवम् अधुना तावत् अस्माकं क्रमे तुदादिप्रकरणस्यास्य पञ्चमः एषः पाठः तत्र आरब्धो भवति। पञ्चमे अस्मिन् पाठे तत्र अग्रिमः धातुः अस्माभिः पठनीयः वर्तते शुर ऐश्वर्यदीप्त्योः इति। अनयोः द्वयोः अर्थयोः अयं भवति तत्र धातुः। तत्र ऐश्वर्यम् अपि च दीप्तिः, दीप्तिः नाम प्रकाशः इति अनयोः द्वयोः अर्थयोः अयं धातुः भवति। मूले लटः एकं रूपं सुरति, लिटः च एकं रूपं सुषोरा इति प्रदत्तं वर्तते। आशीर्लिङ्गः अपि सूर्यात् इति रूपं प्रदत्तं वर्तते। रूपाणि कथयामः। तत्र लटि सुरति सुरतः सुरन्ति सुरसि सुरथः सुरथ सुरामि सुरावः सुरामः। आम् लिटि सुषोर सुषुरत्तुः सुषुरुः सुषोरिथ सुषुरत्थुः सुषुर सुषोर सुषुरिव सुषुरिम लुटि तत्र भवति सोरिता सोरितारौ सोरितारः सोरितासि सोरितास्थः सोरितास्थः सोरितास्मि सोरितास्वः सोरितास्मः। लृटि भवति सोरिष्यति सोरिष्यतः सोरिष्यन्ति सोरिष्यसि सोरिष्यथः सोरिष्यथः सोरिष्यामि सोरिष्यावः सोरिष्यामः। लोटि
सुरतु सुरतात् सुरतां सुरन्तु सुरसुरतात् सुरतं सुरतः सुराणि सुरावसुराम विधिलिङ्गि सुरेत् सुरेतां सुरेयुः सुरेः सुरेतं सुरेत सुरेयं सुरेव सुरेम एवं खलु ततः अग्रे भवति आशीर्लिङ्गि तत्र तदेव दीर्घः भविष्यति हलि च इत्यनेन सूर्यात् सूर्यास्तां सूर्यासुः सूर्याः सूर्यास्तं सूर्यास्ता सूर्यासं सूर्यास्व सूर्यास्म लुङि असोरीत् असोरिष्टाम् असोरिषुः असोरीः असोरिष्टम् असोरिष्ट असोरिषम् असोरिष्व असोरिष्म लृङि असोरिष्यत् असोरिष्यताम् असोरिष्यन् असोरिष्यः असोरिष्यतम् असोरिष्यत असोरिष्यम् असोरिष्याव असोरिष्याम इति इमानि रूपाणि भवन्ति लृङि अग्रे धातुः वर्तते कुरशब्दे शब्दार्थकः अयं धातुः कुरति कूर्यात् इति रूपद्वयं दत्तम् अस्ति ततः कथयति अत्र नभकूर्च्छुराम् इति निषेधो न करोतेरेव तत्र ग्रहणादित्याहुः इति अयं च निषेधः पूर्वम् अस्माभिः पठितः वर्तते दीर्घस्य निषेधः सः अत्र न प्रवर्तते इति अत्र उच्यमानम् अस्ति समीचीनम् तर्हि प्रकृते लटि रूपाणि कुरति कुरतः कुरन्ति कुरसि कुरथः कुरथः कुरामि कुरावः कुरामः लिटि चुकोर चुकुरतुः चुकुरुः चुकोरिथ चुकुरुथ चुकुरथुः चुकुर चुकोर चुकुरिव चुकुरिम समीचीनम् लुटि कोरिता कोरितारो कोरितारः कोरितासि कोरितास्थः कोरितास्थ कोरितास्मि कोरितास्वः कोरितास्मः लृटि कोरिष्यति कोरिष्यतः कोरिष्यन्ति कोरिष्यसि कोरिष्यथः कोरिष्यथः कोरिष्यामि कोरिष्यावः कोरिष्यामः लोटि कुरतु कुरतात् कुरतां कुरन्तु कुरु कुरतात् कुरतं कुरत कुराणि कुर्राव कुराम लङि अकुरत् अकुरताम् अकुरन् अकुरः अकुरतम् अकुरत अकुरम् अकुराव अकुराम सम्यक् विधिः कुरेत् कुरेतां कुरेयुः कुरेः कुरेतं कुरेत कुरेयं कुरेव कुरेम आशीर्लिङ्गि कूर्यात् कूर्यास्तां कूर्यासुः कूर्याः कूर्यास्तं कूर्यास्ता कूर्यासं कूर्यास्व कूर्यास्म इति इमानि रूपाणि भवन्ति सम्यक् ततः लुङ्लकारः लुङि तत्र अकोरीत् अकोरिष्टाम् अकोरिषुः अकोरीः अकोरिष्टम् अकोरिष्ट अकोरिषम् अकोरिष्व अकोरिष्म इति इमानि रूपाणि लृङि अकोरिष्यत् अकोरिष्यताम् अकोरिष्यन् अकोरिष्यः अकोरिष्यतम् अकोरिष्यत अकोरिष्यम् अकोरिष्याव अकोरिष्याम इति इमानि रूपाणि तत्र भवन्ति ततः अग्रे धातुः भवति खुरच्छेदने छेदनार्थकः अयं धातुः तस्य लटि खुरति खुरतः खुरन्ति खुरसि खुरथः खुरथ खुरामि खुरावः खुरामः अग्रे लिटि चुखोर चुखुरतुः चुखुरुः चुखोरिथ चुखुरथुः चुखुर चुखोर चुखुरिव चुखुरिम सम्यक् ततः अग्रे लुट्लकारः भवति खोरिता खोरितारो खोरितारः खोरितासि खोरितास्थः खोरितास्थ खोरितास्मि खोरितास्वः खोरितास्मः सम्यक् तदनन्तरं तत्र अग्रे भवति लृट्लकारः खोरिष्यति खोरिष्यतः खोरिष्यन्ति खोरिष्यसि खोरिष्यथः खोरिष्यथ खोरिष्यामि खोरिष्यावः खोरिष्यामः लोटि
खुरतु खुरतात् खुरतां खुरन्तु खुरखुरतात् खुरतं खुरत खुराणि खुर्राव खुर्राम लङि अखुरत् अखुरताम् अखुरन् अखुरः अखुरतम् अखुरत अखुरम् अखुराव अखुराम विधिरिङि खुरेत् खुरेतां खुरेयुः खुरेः खुरेतं खुरेत खुरेयं खुरेव खुरेम आशीलिङि खूर्यात् खूर्यास्तां खूर्यासुः खूर्याः खूर्यास्तं खूर्यास्त खूर्यासं खूर्यास्व खूर्यास्म लुङि अखोरीत् अखोरिष्टाम् अखोरिषुः अखोरीः अखोरिष्टम् अखोरिष्टा अखोरिषम् अखोरिष्म अखोरिष्म अखोरिष्व अखोरिष्म लृङि अखोरिष्यत् अखोरिष्यताम् अखोरिष्यन् अखोरिष्यः अखोरिष्यतम् अखोरिष्यत अखोरिष्यम् अखोरिष्याव अखोरिष्याम अग्रे वर्तते मूरधातुः मूरसंवेष्टने संवेष्टनार्थः अयं धातुः भवति वेष्टनविशेषः लटि मुरति मुरतः मुरन्ति मुरसि मुरथः मुरथ मुरामि मुरावः मुरामः लिटि मुमोर मुमुरतुः मुमुरुः मुमोरिथ मुमुरुथुः मुमुर मुमोर मुमुरिव मुमुरिम लुटि मोरिता मोरितारो मोरितारः मोरितासि मोरितास्थः मोरितास्थ मोरितास्मि मोरितास्वः मोरितास्मः लृटि मोरिष्यति मोरिष्यतः मोरिष्यन्ति मोरिष्यसि मोरिष्यथः मोरिष्यथ मोरिष्यामि मोरिष्यावः मोरिष्यामः लोटि मुरत् मुरतात् मुरतां मुरन्तु मुरमुरतात् मुरतं मुरतमुराणि मुराव मुराम लङि अमुरत् अमुरताम् अमुरन् अमुरः अमुरतम् अमुरता अमुरम् अमुराव अमुराम विधिरिङि मुरेत् मुरेतां मुरेयुः मुरेः मुरेतं मुरेत मुरेयं मुरेव मुरेम आशीलिङि मूर्यात् मूर्यास्तां मूर्यासुः मूर्याः मूर्यास्तं मूर्यास्ता मूर्यासं मूर्यास्व मूर्यास्म लुङि अमोरीत् अमोरिष्टाम् अमोरिषुः अमोरीः अमोरिष्टम् अमोरिष्टा अमोरिषम् अमोरिष्व अमोरिष्म आशीर्लिङि अमोरिष्यत् अमोरिष्यताम् अमोरिष्यन् अमोरिष्यः अमोरिष्यतम् अमोरिष्यत अमोरिष्यम् अमोरिष्याव अमोरिष्याम सम्यक् अग्रे धातुः भवति क्षुरविलेखने विलेखनार्थकः भवति अयमपि धातुः एवं किल तर्हि तत्र आम् एवं लटि क्षुरति क्षुरतः क्षुरन्ति क्षुरसि क्षुरथः क्षुरथ क्षुरामि क्षुरावः क्षुरामः इति इमानि रूपाणि भवन्ति अग्रे लिट्लकारः भवति अभ्यासादिकार्यं कृत्वा चुक्षोरचुक्षुरतुः चुक्षुरुः चुक्षोरिथ चुक्षुरथुः चुक्षुरा चुक्षोर चुक्षुरिव चुक्षुरिम लुटि क्षोरिता क्षोरितारौ क्षोरितारः क्षोरितासि क्षोरितास्थः क्षोरितास्थ क्षोरितास्मि क्षोरितास्वः क्षोरितास्मः लृटि क्षोरिष्यति क्षोरिष्यतः क्षोरिष्यन्ति क्षोरिष्यसि क्षोरिष्यथः क्षोरिष्यथ क्षोरिष्यामि क्षोरिष्यावः क्षोरिष्यामः लोटि क्षुरतु क्षुरतात् क्षुरतां क्षुरन्तु क्षुरतात् क्षुरतं क्षुरत क्षुराणि क्षुराव क्षुराम लङि अक्षुरत् अक्षुरताम् अक्षुरन् अक्षुरः अक्षुरतम् अक्षुरत अक्षुरम् अक्षुराव अक्षुराम विधिरिङि क्षुरेत् क्षुरेतां क्षुरेयुः क्षुरेः क्षुरेतं क्षुरेत क्षुरेयं क्षुरेव क्षुरेम आशीर्लिङि क्षूर्यात् क्षूर्यास्तां क्षूर्यासुः क्षूर्याः क्षूर्यास्तं क्षूर्यास्ता क्षूर्यासं क्षूर्यास्व क्षूर्यास्म लुङि अक्षोरीत् अक्षोरिष्टाम् अक्षोरिषुः अक्षोरीः अक्षोरिष्टम् अक्षोरिष्ट अक्षोरिषम् अक्षोरिष्व अक्षोरिष्म लृङि अक्षोरिष्यत् अक्षोरिष्यताम् अक्षोरिष्यन् अक्षोरिष्यः अक्षोरिष्यतम् अक्षोरिष्यत अक्षोरिष्यम् अक्षोरिष्याव अक्षोरिष्याम इति इमानि रूपाणि भवन्ति आम् ततः अग्रे धातुः भवति घुर भीमार्थशब्दयोः भीमार्थ नाम भयङ्करः शब्दार्थं तु वयं जानीमः अस्तु तत्र लटि
घुरति घुरतः घुरन्ति, घुरसि घुरथः घुरथ घुरामि घुरावः घुरामः। लिटि जुघोर जुघर जुघरतुः जुघुरुः जुघोरिथ जुघरथुः जुघुर जुघोर जुघुरिव जुघुरिम। लुटि घोरिता घोरितारो घोरितारः घोरितासि घोरितास्थः घोरितास्थ घोरितास्मि घोरितास्वः घोरितास्मः। सम्यक्। लृटि घोरिष्यति घोरिष्यतः घोरिष्यन्ति घोरिष्यसि घोरिष्यथः घोरिष्यथ घोरिष्यामि घोरिष्यावः घोरिष्यामः। ततः लोटि घुरतु घुरतात् घुरतां घुरन्तु घुर घुरतात् घुरतं घुरत घुराणि घुराव घुराम। लङि अघुरत् अघुरताम् अघुरन् अघुरः अघुरतम् अघुरत अघुरम् अघुराव अघुराम। ततः विधिलिङि घुरेत् घुरेतां घुरेयुः घुरेः घुरेतं घुरेत घुरेयं घुरेव घुरेम। आशीर्लिङि घूर्यात् घूर्यास्तां घूर्यासुः घूर्याः घूर्यास्तं घूर्यास्त घूर्यासं घूर्यास्व घूर्यास्म। लुङि अघोरीत् अघोरिष्टाम् अघोरिषुः अघोरीः अघोरिष्टम् अघोरिष्ट अघोरिषम् अघोरिष्व अघोरिष्म। लृङि अघोरिष्यत् अघोरिष्यताम् अघोरिष्यन् अघोरिष्यः अघोरिष्यतम् अघोरिष्यत अघोरिष्यम् अघोरिष्याव अघोरिष्याम इति इमानि रूपाणि भवन्ति। सम्यक्। अग्रे धातुः वर्तते पुर अग्रगमने। सम्यक्। अतः लटि पुरति पुरतः पुरन्ति पुरसि पुरथः पुरथ पुरामि पुरावः पुरामः। लिटि पुपोर पुपरत् पुपुर पुपुरतुः पुपरुः पुपोरिथ पुपरथु पुपुरथुः पुपुर पुपोर पुपुरिव पुपुरिम। लोटि पोरिता क्षन्तव्य लुटि पोरिता पोरितारो पोरितारः पोरितासि पोरितास्थः पोरितास्थ पोरितास्मि पोरितास्वः पोरितास्मः। ततः लृटि पोरिष्यति पोरिष्यतः पोरिष्यन्ति पोरिष्यसि पोरिष्यथः पोरिष्यथ पोरिष्यामि पोरिष्यावः पोरिष्यामः। ततः लोटि पुरतु पुरतात् पुरतां पुरन्तु पुरपुरतात् पुरतं पुरत पुराणि पुराव पुराम। लङि अपुरत् अपुरताम् अपुरन् अपुरः अपुरतम् अपुरत अपुरम् अपुराव अपुराम। विधिलिङि पुरेत् पुरेतां पुरेयुः पुरेः पुरेतं पुरेत पुरेयं पुरेव पुरेम। आशीर्लिङि पूर्यात् पूर्यास्तां पूर्यासुः पूर्याः पूर्यास्तं पूर्यास्त पूर्यासं पूर्यास्व पूर्यास्म। लुङि अपोरीत् अपोरिष्टाम् अपोरिषुः अपोरीः अपोरिष्टम् अपोरिष्ट अपोरिषम् अपोरिष्व अपोरिष्म। लृङि अपोरिष्यत् अपोरिष्यताम् अपोरिष्यन् अपोरिष्यः अपोरिष्यतम् अपोरिष्यत अपोरिष्यम् अपोरिष्याव अपोरिष्याम। सम्यक्। ततः अग्रे धातुः भवति व्रुः उद्यमने ऊदित अस्ति अयं धातुः। अतः तत्र अस्माभिः स्वरति सूति सूयति धूयोदितो वा इति स्मर्तव्यं। सम्यक्। तत्र तत्र निमित्तेषु मूले कथयति दन्त्योष्ठ्यादिः नाम वकारादिः पवर्गादिरित्यन्ये केषाञ्चन मते पवर्गादिरपि अयं वर्तते इति भावः। अस्तु। आम्। तर्हि लटि वृहति वृहतः वृहन्ति वृहसि वृहथः वृहथ वृहामि वृहावः वृहामः। लिटि ववर्ह ववर्हिता क्षन्तव्य ववर्ह ववृहत्तुः ववृहुः ववर्हिथ ववृहथुः ववृह ववर्ह ववृहिव ववृहिम। सम्यक्। ततः लुटि इटः पक्षे वर्हिता वर्हितारो वर्हितारः वर्हितासि वर्हितास्थः वर्हितास्थ वर्हितास्मि वर्हितास्वः वर्हितास्मः। इडभावपक्षे होढः झषस्ततोर्धोधः ढोडे लोपः इत्यादिकं सर्वं कृत्वा
वर्धा वर्धारौ वर्धारः वर्धासि वर्धास्थः वर्धास्थ वर्धास्मि वर्धास्वः वर्धास्मः। लृटि इटः पक्षे वर्हिष्यति वर्हिष्यतः वर्हिष्यन्ति वर्हिष्यसि वर्हिष्यथः वर्हिष्यथ वर्हिष्यामि वर्हिष्यावः वर्हिष्यामः। ततः इडभावपक्षे वर्क्ष्यति वर्क्ष्यतः वर्क्ष्यन्ति वर्क्ष्यसि वर्क्ष्यथः वर्क्ष्यथ वर्क्ष्यामि वर्क्ष्यावः वर्क्ष्यामः। लोटि वृहतु वृहतात् वृहतां वृहन्तु वृहतात् वृहतं वृहत वृहाणि वृहाव वृहाम। लङि अवृहत् अवृहताम् अवृहन् अवृहः अवृहतम् अवृहत अवृहम् अवृहाव अवृहाम। विधिङि वृहेत् वृहेतां वृहेयुः वृहेः वृहेतं वृहेत वृहेयं वृहेव वृहेम। ततः आशीर्लिङि वृह्यात् वृह्यास्तां वृह्यासुः वृह्याः वृह्यास्तं वृह्यास्त वृह्यासं वृह्यास्व वृह्यास्म। लुङि तत्र अवृक्षत् अवृक्षताम् अवृक्षन् शलयोधः दण्डः क्षः इति क्षप्रत्यय क्ष चिलेः क्षः एवं खलु। अवृक्षः अवृक्षतम् अवृक्षत अवृक्षम् अवृक्षाव अवृक्षाम। ततः लृङि इटः पक्षे अवर्हिष्यत् अवर्हिष्यताम् अवर्हिष्यन् अवर्हिष्यः अवर्हिष्यतम् अवर्हिष्यत अवर्हिष्यम् अवर्हिष्याव अवर्हिष्याम। इडभावपक्षे अवर्क्षत् अवर्क्षताम् अवर्क्ष्यन् अवर्क्ष्यः अवर्क्षतम् अवर्क्षत अवर्क्ष्यम् अवर्क्ष्याव अवर्क्ष्याम इति वृहु इति धातोः रूपाणि भवन्ति। अग्रे अस्ति पुस्तके मूले त्रुः स्त्रुः तृंहु हिंसार्थाः कानिचन रूपाणि अपि दत्तानि सन्ति। तृहति ततर्ह स्त्रुहति तस्तर्ह तर्हिता तर्ढः स्तर्हिता स्तर्ढः अतृंहित अताङ्क्षीत् अतार्ढाम् इति इमानि रूपाणि दत्तानि सन्ति। अस्तु, वयं क्रमशः वदामः एकमेकं धातुं गृहीत्वा। त्रुः इत्यस्य यः यः धातुः उदितः अस्ति, अत्र सर्वेपि एते त्रयः अपि उदितः एव वर्तन्ते। तत्र तदेव इडुविकल्पव्यवस्था अवश्यं स्मर्तव्या। तृहति तृहतः तृहन्ति तृहसि तृहथः तृहथ तृहामि तृहावः तृहामः। सम्यक्। ततः लिट्लकारः भवति। मूले ततर्ह इति एकं रूपं दत्तमस्ति। ततर्ह ततृहतुः ततृहुः ततर्हिथ ततृहथुः ततृह ततर्ह ततृहिव ततृहिम। सम्यक्। लोटि तर्हिता तर्हितारौ तर्हितारः तर्हितासि तर्हितास्थः तर्हितास्थ तर्हितास्मि तर्हितास्वः तर्हितास्मः इति इमानि रूपाणि भवन्ति। इडभावपक्षे तर्ढा तर्ढारौ तर्ढारः तर्ढासि तर्ढास्थः तर्ढास्थ तर्ढास्मि तर्ढास्वः तर्ढास्मः इति इमानि रूपाणि भवन्ति। ततः लृटि लुटः उक्तानि खलु। इदानीम् अधुना लृट् अस्ति अग्रे। तस्य इटः पक्षे तर्हिष्यति तर्हिष्यतः तर्हिष्यन्ति तर्हिष्यसि तर्हिष्यथः तर्हिष्यथ तर्हिष्यामि तर्हिष्यावः तर्हिष्यामः। इडभावपक्षे तर्क्ष्यति तर्क्षतः तर्क्ष्यन्ति तर्क्ष्यसि तर्क्षथः तर्क्षथ तर्क्ष्यामि तर्क्ष्यावः तर्क्ष्यामः। लोटि तृहतु तृहतात् तृहतां तृहन्तु तृह तृहतात् तृहतं तृहत तृहाणि तृहाव तृहम। लङि अतृहत् अतृहताम् अतृहन् अतृहः अतृहतम् अतृहत अतृहम्
अत्रहाव अत्रहाम इति त्रिहे त्रिहेतां त्रिहेयुः त्रिहेः त्रिहेतं त्रिहेत त्रिहेयं त्रिहेव त्रिहेम आशीलिङ्गि त्रिह्यात् त्रिह्यास्तां त्रिह्यासुः त्रिह्याः त्रिह्यास्तं त्रिह्यास्त त्रिह्यासं त्रिह्यास्व त्रिह्यास्म लुङ्लकारे तत्र अत्रिहीत् अत्रिहिष्टाम् अत्रिहिषुः अत्रिहीः अत्रिहिष्टम् अत्रिहिष्ट अत्रिहिषम् अत्रिहिष्व अत्रिहिष्म इति इडः पक्षे इडभावपक्षे अतृक्षत् अतृक्षताम् अतृक्षन् क्षः इति भविष्यति अतृक्षः अतृक्षतम् अतृक्षत अतृक्षम् अतृक्षाव अतृक्षाम लृङ्लकारे इटः पक्षे अतर्हिष्यत् अतर्हिष्यताम् अतर्हिष्यन् अतर्हिष्यः अतर्हिष्यतम् अतर्हिष्यत अतर्हिष्यम् अतर्हिष्याव अतर्हिष्याम पक्षे अतर्क्षत् अतर्क्षताम् अतर्क्षन् अतर्क्षः अतर्क्षतम् अतर्क्षत अतर्क्ष्यम् अतर्क्ष्याव अतर्क्ष्याम इति इमानि रूपाणि भवन्ति। समीचीनम्। अग्रे धातुः भवति तत्र स्त्रुः इति तस्य स्त्रुहति तस्तर्ह इति लिटः रूपद्वयं दत्तम् अस्ति लुटि अपि स्तर्ढः इति दत्तम् अस्ति स्तर्हिता स्तर्ढा अस्तु लटि आदौ रूपाणि वदामः स्त्रुहति स्त्रुहतः स्त्रुहन्ति स्त्रुहसि स्त्रुहथः स्त्रुहथ स्त्रुहामि स्त्रुहाव स्त्रुहाम स्त्रुहावः स्त्रुहामः लिटि तस्तर्ह तस्त्रुहतु तस्त्रुहतुः तस्त्रुहुः तस्तर्हिथ तस्त्रुहथुः तस्त्रुह तस्तर्ह तस्त्रुहिव तस्त्रुहिम लुटि इटः पक्षे स्तर्हिता स्तर्हितारौ स्तर्हितारः स्तर्हितासि स्तर्हितास्थः स्तर्हितास्थ स्तर्हितास्मि स्तर्हितास्वः स्तर्हितास्मः इडभावपक्षे स्तर्ढा स्तर्ढारौ स्तर्ढारः स्तर्ढासि स्तर्ढास्थः स्तर्ढास्थ स्तर्ढास्मि स्तर्ढास्वः स्तर्ढास्मः लुटि परस्मैपदपक्षे स्तर्हिष्यति स्तर्हिष्यतः स्तर्हिष्यन्ति स्तर्हिष्यसि स्तर्हिष्यथः स्तर्हिष्यथ स्तर्हिष्यामि स्तर्हिष्यावः स्तर्हिष्यामः इडभावपक्षे स्तर्क्ष्यति स्तर्क्षतः स्तर्क्ष्यन्ति स्तर्क्ष्यसि स्तर्क्षथः स्तर्क्ष्यथ स्तर्क्ष्यामि स्तर्क्ष्यावः स्तर्क्ष्यामः लोटि स्त्रुहतु स्त्रुहतात् स्त्रुहतां स्त्रुहन्तु स्त्रुह स्त्रुहतात् स्त्रुहतं स्त्रुहत स्त्रुहाणि स्त्रुहाव स्त्रुहाम लङि अस्त्रुहत् अस्त्रुहताम् अस्त्रुहन् अस्त्रुहः अस्त्रुहतम् अस्त्रुहत अस्त्रुहम् अस्त्रुहाव अस्त्रुहाम विधिलिङि स्त्रुहेत् स्त्रुहेतां स्त्रुहेयुः स्त्रुहेः स्त्रुहेतं स्त्रुहेत स्त्रुहेयं स्त्रुहेव स्त्रुहेम आशीर्लिङि स्त्रुह्यात् स्त्रुह्यास्तां स्त्रुह्यासुः स्त्रुह्याः स्त्रुह्यास्तं स्त्रुह्यास्त स्त्रुह्यासं स्त्रुह्यास्व स्त्रुह्यास्म लुङि इटः पक्षे अस्तर्हीत् अस्तर्हिष्टाम् अस्तर्हिषुः अस्तर्हीः अस्तर्हिष्टम् अस्तर्हिष्ट अस्तर्हिषम् अस्तर्हिष्व अस्तर्हिष्म इडभावपक्षे अस्त्रुक्षत् अस्त्रुक्षताम् अस्त्रुक्षन् अस्त्रुक्षः अस्त्रुक्षतम् अस्त्रुक्षत अस्त्रुक्षम् अस्त्रुक्षाव अस्त्रुक्षाम लृङि परस्मैपदे नैव लृङि इट् पक्षे अस्तर्हिष्यत् अस्तर्हिष्यताम् अस्तर्हिष्यन् अस्तर्हिष्यः अस्तर्हिष्यतम् अस्तर्हिष्यत अस्तर्हिष्यम् अस्तर्हिष्याव अस्तर्हिष्याम इडभावपक्षे अस्तर्क्षत् अस्तर्क्षताम् अस्तर्क्षन् अस्तर्क्ष्यः अस्तर्क्षतम् अस्तर्क्षत अस्तर्क्ष्यम् अस्तर्क्ष्याव अस्तर्क्ष्याम
ततः अग्रे धातुः भवति तृंहू इति। तस्य रूपाणि इदानीं वदामः। तस्य लुङि विशेषाः उक्ताः सन्ति। अतृंहीत्, अताङ्क्षीत्, अतानुण्ढान् इत्यादीनि। अस्तु, लिटि आदौ रूपाणि वदामः। तृंहू हिंसायां क्षन्तव्यः। तृंहति, तृंहतः, तृंहन्ति, नैव एवं प्रकृते अनिदितां हलुपधायाः इत्यादिना नलोपः भविष्यति खलु। तृहति, तृहतः, तृहन्ति, तृहसि, तृहथः, तृहथ, तृहामि, तृहावः, तृहामः। समीचीनं। ततः लिटि ततृंह, ततृंहथुः, ततृंहुः, ततृंहिथ, ततृंहथुः, ततृंह, ततृंह, ततृंहिव, ततृंहिम। लुटि इटः पक्षे तृंहिता, तृंहितारौ, तृंहितारः, तृंहितासि, तृंहितास्थः, तृंहितास्थ, तृंहितास्मि, तृंहितास्वः, तृंहितास्मः। इडभावपक्षे तृण्ढा, तृण्ढा, तृण्ढारौ, तृण्ढारः, तृण्ढासि, तृण्ढास्थः, तृण्ढास्थ, तृण्ढास्मि, तृण्ढास्वः, तृण्ढास्मः। लृडि इटः पक्षे तृंहिष्यति, तृंहिष्यतः, तृंहिष्यन्ति, तृंहिष्यसि, तृंहिष्यथः, तृंहिष्यथ, तृंहिष्यामि, तृंहिष्यावः, तृंहिष्यामः। इडभावपक्षे तृंक्षति, तृंक्षतः, तृंक्षन्ति, तृंक्षसि, तृंक्षथः, तृंक्षथ, तृंक्ष्यामि, तृंक्ष्यावः, तृंक्ष्यामः। समीचीनम्। ततः अग्रे भवति लोट्लकारः। तृहतु, तृहतां, तृहतु, तृहतात्, तृहतां, तृहन्तु, तृह, तृहतं, तृह, तृहतात्, तृहतं, तृहत, तृहाणि, तृहाव, तृहाम इत्येवं रूपाणि भवन्ति। ततः लङि अतृहत्, अतृहताम्, अतृहताम्, अतृहन्, अतृहः, अतृहतम्, अतृहत, अतृहम्, अतृहाव, अतृहाम। विधिलिङि तृहेत्, तृहेतां, तृहेयुः, तृहेः, तृहेतं, तृहेत, तृहेयं, तृहेव, तृहेम। आश्रितलिङि तृह्यात्, तृह्यास्तां, तृह्यासुः, तृह्याः, तृह्यास्तं, तृह्यास्त, तृह्यासं, तृह्यास्व, तृह्यास्म। लुङि अतृंहीत् इटः पक्षे अतृंहीत्, अतृंहिष्टाम्, अतृंहिषुः, अतृंहीः, अतृंहिष्टाम्, अतृंहिष्ट, अतृंहिषि, अतृंहिष्यम्, नैव अतृंहिषम्, अतृंहिष्व, अतृंहिष्म। इडभावपक्षे अतार्ङ्क्षीत्, अतार्ण्ढाम्, अतार्ङ्क्षुः, अतार्ङ्क्षीः, अतार्ण्ढम्, अतार्ण्ढ, अतार्ङ्क्षम्, अतार्ङ्क्ष्व, अतार्ङ्क्ष्म इति इमानि रूपाणि भवन्ति। लृङि इटः पक्षे अतृंहिष्यत्, अतृंहिष्यताम्, अतृंहिष्यन्, अतृंहिष्यः, अतृंहिष्यतम्, अतृंहिष्यत, अतृंहिष्यम्, अतृंहिष्याव, अतृंहिष्याम। इडभावपक्षे अतृंक्षत्, अतृंक्षताम्, अतृंक्षन्, अतृंक्षन्, अतृंक्ष्यः, अतृंक्षतम्, अतृंक्षत, अतृंक्षम्, अतृंक्ष्याव, अतृंक्षाम इति इमानि रूपाणि भवन्ति। ततः तत्र अग्रे अग्रिमः धातुः
पठनीयः अस्ति। सः अस्ति धातुः इषु इच्छायाम् इति। सम्यक्। पूर्वम् अस्माभिः इषुगमीयमान् छः इति सूत्रं पठितं वर्तते। सः अत्र तद् सूत्रमत्र स्मर्तव्यम्। इच्छति इति लट्लकारे अस्य धातोः रूपं भवति। इच्छति इच्छतः इच्छन्ति, इच्छसि इच्छतः इच्छथ, इच्छामि इच्छावः इच्छामः। लिटि तु अभ्यासस्य सवर्ण इत्यादिकं तत्र स्मर्तव्यम्। अतः तत्र इयेष ईषतुः ईषुः, इयेष इयेषिथ ईषथुः ईश, इयेष इयेष ईशिव ईशिम इति इमानि रूपाणि भवन्ति। इषु इच्छायाम् उदित् अयं धातुः। सम्यक्। प्रकृते अयमपि वेट्कत्वं भजते। तीषसः ऋभुरुषिः इत्यादिना सूत्रेण वेटकत्वं भविष्यति। अतः लुटि इटः पक्षे एषिता एषितारौ एषितारः, एषितासि एषितास्थः एषितास्था, एषितास्मि एषितास्वः एषितास्मः। तदभावपक्षे एष्टा एष्टारौ एष्टारः, एष्टासि एष्टास्थः एष्टास्था, एष्टास्मि एष्टास्वः एष्टास्मः। लृटि तु एकविधमेव रूपम्। एषिष्यति एषिष्यतः एषिष्यन्ति, एषिष्यसि एषिष्यत्थः एषिष्यथ, एषिष्यामि एषिष्यावः एषिष्यामः। सकर्मकः भवति धातुः। लोटि इच्छतु इच्छतात् इच्छताम् इच्छन्तु, इच्छ इच्छतात् इच्छतम् इच्छत, इच्छानि इच्छावः इच्छानि इच्छाव इच्छाम। लङि आडजादिनाम आटश्च इति स्मर्तव्यम्। ऐच्छत् ऐच्छताम् ऐच्छन्। मूले पश्यामः चेत् एषिता एष्टा एषिष्यति इष्यात् ऐषीत् इत्यादीनि रूपाणि दत्तानि सन्ति। अस्तु, पुनः नाम लङः रूपाणि वदामः। ऐच्छत् ऐच्छताम् ऐच्छन्, ऐच्छः ऐच्छतम् ऐच्छत, ऐच्छम् ऐच्छाव ऐच्छाम। विधिनी इच्छेत् इच्छेताम् इच्छेयुः, इच्छेः इच्छेतम् इच्छेत, इच्छेयम् इच्छेव इच्छेम। आशीर्लिङ्गि इष्यात् इष्यास्ताम् इष्यासुः, इष्याः इष्यास्तम् इष्यास्त, इष्यासम् इष्यास्व इष्यास्म इति इमानि रूपाणि भवन्ति। लुङि ऐषीत् इति एकं रूपं मूले प्रदत्तमस्ति। ऐषीत् ऐशिष्टाम् ऐशिषुः, ऐषीः ऐशिष्टम् ऐशिष्ट, ऐशिषम् ऐशिष्व ऐशिष्म। अपि च वस्तुतः मया व्याख्या अपि द्रष्टव्या, परन्तु एकत्र अहं भ्रान्तः। क्व भ्रान्तः इति चेत् व्याख्यात्र उक्तं खलु षु धातुः। मूले षु इति धातुः तु नास्ति, मूले तु शुर् इति धातुः अस्ति। वा न वा? अतः व्याख्यात्र तत्र षु धातुः इति उक्तमस्ति। अस्तु, तत्र रेफः अपि योजनीयः। शुर् धातुषोपदेशः। तदनन्तरम् अन्येषां धातूनां विषये अपि उक्तवान् अस्ति। पश्यन्तु अग्रे पठामि व्याख्यां। कुरशब्दे करोते रेवेति व्याख्यानमेवत्र शरणं। बृहूधातुः ऋदुपदः, ऊदित्वाद्वेटकः, पवर्गादिः, पवर्गादिरिति पवर्गतृतीयादिरित्यर्थः। त्रुः स्त्रुः तृंः इति त्रयोप्रकारवन्तः। तृतीयोऽनुस्वारवान् ऊदित्वात् वेट् तर्ढ इति। त्रिहेस्तासि ढत्व धत्व ष्टुत्व ढलोपाः। एवं स्तर्ढ तृण्ढ अतर्हीत् अतार्क्षीत् अतर्हीत् अतार्क्षीत् अस्तर्हीत् अस्तार्क्षीत् इति सिद्धवत्कृत्याः। अतंह्रीत् अतांक्षीत् तृंहेः इडभावे हलन्तलक्षणवृद्धौ रपरत्वं हस्य ढः ढस्य कः षत्वम् अनुस्वारस्य परसवर्णोऽङ्कारः इति भावः।
अताण्ढामिति तृंहेस्तसः तामि सिचि इडभावे लोपे हलन्तलक्षणवृद्धौ ढत्वधत्वष्टुत्वढलोपाः इति भावः एवम् अस्तार्ढाम् अतार्ढाम् अस्तु। इतः अग्रे स्फुर् एतस्य विषये वदिष्यते। अस्तु, वयं तु इष इति धातुं पठन्तः स्मः। तत्र च लृङ्लकारस्य रूपाणि नोक्तानि खलु, अन्तिमस्य वदामि। ऐशिष्यत् ऐशिष्यताम् ऐशिष्यन् ऐशिष्यः ऐशिष्यतम् ऐशिष्यत ऐशिष्यम् ऐशिष्याव ऐशिष्याम इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। अग्रिमम् इदानीं धातुं पश्यामः। मिष इति अस्ति अग्रिमः धातुः। स्पर्धायां स्पर्धार्थकः एषः भवति धातुः। तत्र मिषति इति लट्लकारस्य एकं रूपं मूले प्रदत्तं वर्तते। मेषिता इति लुटः अपि वर्तते। आदौ लटि कथयामः। मिषति मिषतः मिषन्ति मिषसि मिषथः मिषतः मिषामि मिषावः मिषामः। सम्यक्। ततः अग्रे लिटि मिमेष मिमिषतुः मिमिषुः मिमेषिथ मिमिषथुः मिमिष मिमेष मिमिषिव मिमिषिम इति इमानि रूपाणि भवन्ति। लुटि मेषिता मेषितारौ मेषितारः मेषितासि मेषितास्थः मेषितास्थ मेषितास्मि मेषितास्वः मेषितास्मः इति इमानि रूपाणि भवन्ति। लृटि मेषिष्यति मेषिष्यतः मेषिष्यन्ति मेषिष्यसि मेषिष्यथः मेषिष्यथ मेषिष्यामि मेषिष्यावः मेषिष्यामः इति इमानि च रूपाणि अत्र भवन्ति। ततः लोटि मिषतु मिषतात् मिषतां मिषन्तु मिष मिषतात् मिषतं मिषत मिषाणि मिषाव मिषाम। लङि अमिषत् अमिषताम् अमिषन् अमिषः अमिषतम् अमिषत अमिषम् अमिषाव अमिषाम। विधिलिङि मिषेत् मिषेतां मिषेयुः मिषेः मिषेतं मिषेत मिषेयं मिषेव मिषेम। आशीर्लिङि मिष्यात् मिष्यास्तां मिष्यासुः मिष्याः मिष्यास्तं मिष्यास्त मिष्यासं मिष्यास्व मिष्यास्म। लुङि अमेषीत् अमेषिष्टाम् अमेषिषुः अमेषीः अमेषिष्टम् अमेषिष्ट अमेषिषम् अमेषिष्व अमेषिष्म। लृङि अमेषिष्यत् अमेषिष्यताम् अमेषिष्यन् अमेषिष्यः अमेषिष्यतम् अमेषिष्यत अमेषिष्यम् अमेषिष्याव अमेषिष्याम इति तत्र मिष धातोः स्पर्धार्थे विद्यमानस्य धातोः अयम् अर्थः भवति। ततः अग्रे धातुः वर्तते किल। किल श्वैत्यक्रीडनयोः श्वैत्यार्थे क्रीडनार्थे च अयं धातुः भवति। श्वेतीभवनं शैत्यम् अथवा श्वेतत्वं। तत्र लटि किलति किलतः किलन्ति किलसि किलथः किलथ किलामि किलावः किलामः। लिटि चिकेल चिकिलतुः चिकिलुः चिकेलिथ चिकिलथुः चिकिल चिकेल चिकिलिव चिकिलिम। लुटि केलिता केलितारौ केलितारः केलितासि केलितास्थः केलितास्थ केलितास्मि केलितास्वः केलितास्मः। लृटि केलिष्यति केलिष्यतः केलिष्यन्ति केलिष्यसि केलिष्यथः केलिष्यथ केलिष्यामि केलिष्यावः केलिष्यामः। लोटि किलतु किलतात् किलतां किलन्तु किल किलतात् किलतं किलत किलानि किलाव किलाम। लङि अकिलत् अकिलताम् अकिलन् अकिलः अकिलतम् अकिलत अकिलम् अकिलाव अकिलाम। विधिलिङि किलेत् किलेतां किलेयुः किलेः किलेतं किलेत किलेयं किलेव किलेम। आशीर्लिङि किल्यात् किल्यास्तां किल्यासुः
किल्याः किल्यास्तं किल्यास्त किल्यासं किल्यास्व किल्यास्म। ततः लुङि अकेलीत् अकेलिष्टाम् अकेलिषुः अकेलीः अकेलिष्टम् अकेलिष्ट अकेलिषम् अकेलिष्व अकेलिष्म। लृङि अकेलिष्यत् अकेलिष्यताम् अकेलिष्यन् अकेलिष्यः अकेलिष्यतम् अकेलिष्यत अकेलिष्यम् अकेलिष्याव अकेलिष्याम इति इमानि भवन्ति रूपाणि। अग्रिमः धातुः द्रष्टव्यः तिल स्नेहने तस्य लटि तिलति तिलतः तिलन्ति तिलसि तिलथः तिलथ तिलामि तिलावः तिलामः। लिटि तितेल तितिलतुः तितिलुः तितेलिथ तितिलथुः तितिल तितेल तितिलिव तितिलिम इति भवन्ति इमानि रूपाणि। लिटि लुटि तेलिता तेलितारौ तेलितारः तेलितासि तेलितास्थः तेलितास्थ तेलितास्मि तेलितास्वः तेलितास्मः। सम्यक्। ततः अग्रे भवति लृट्लकारः तेलिष्यति तेलिष्यतः तेलिष्यन्ति तेलिष्यसि तेलिष्यत्थः तेलिष्यथ तेलिष्यामि तेलिष्यावः तेलिष्यामः। लोटि तिलतु तिलतात् तिलतान् तिलन्तु तिलतिलतात् तिलतन् तिलत तिलानि तिलाव तिलाम। लङि अतिलत् अतिलताम् अतिलन् अतिलः अतिलतम् अतिलत अतिलम् अतिलाव अतिलाम। सम्यक्। विधिलिङि तिलेत् तिलेतान् तिलेयुः तिलेः तिलेतं तिलेत तिलेयं तिलेव तिलेम। तत्र आशिलिङि तिल्यात् तिल्यास्तां तिल्यासुः तिल्याः तिल्यास्तं तिल्यास्त तिल्यासं तिल्यास्व तिल्यास्म। लुङि अतेलीत् अतेलिष्टाम् अतेरिषुः अतेरीः अतेलिष्टम् अतेलिष्ट अतेरिषम् अतेरिष्व अतेरिष्म। लृङि अतेलिष्यत् अतेलिष्यताम् अतेलिष्यन् अतेलिष्यः अतेलिष्यतम् अतेलिष्यत अतेलिष्यम् अतेलिष्याव अतेलिष्याम इति इमानि रूपाणि भवन्ति। ततः अग्रे भवति रूपं चिल वसने वसनार्थकः अयं धातुः भवति। चिलति चिलतः चिलन्ति चिलसि चिलथः चिलथः चिलामि चिलावः चिलामः। लिटि चिचेल चिचिलतुः चिचिलुः चिचेलिथ चिचिलथुः चिचिल चिचेल चिचिलिव चिचिलिम। लुटि चेलिता चेलितारौ चेलितारः चेलितासि चेलितास्थः चेलितास्थ चेलितास्मि चेलितास्वः चेलितास्मः। लृटि चेलिष्यति चेलिष्यतः चेलिष्यन्ति चेलिष्यसि चेलिष्यत्थः चेलिष्यथ चेलिष्यामि चेलिष्यावः चेलिष्यामः। लोटि चिलतु चिलतात् चिलतां चिलन्तु चिलचिलतात् चिलतं चिलत चिलानि चिलाव चिलाम। लङि अचिलत् अचिलताम् अचिलन् अचिलः अचिलतम् अचिलत अचिलम् अचिलाव अचिलाम। विधिलिङि चिलेत् चिलेतान् चिलेयुः चिलेः चिलेतं चिलेत चिलेयं चिलेव चिलेम। आशीर्लिङि चिल्यात् चिल्यास्तां चिल्यासुः चिल्याः चिल्यास्तं चिल्यास्त चिल्यासं चिल्यास्व चिल्यास्म। लुङि अचेलीत् अचेलिष्टाम् अचेलिषुः अचेलीः अचेलिष्टम् अचेलिष्ट अचेलिषम् अचेलिष्व अचेलिष्म। लृङि अचेलिष्यत् अचेलिष्यताम् अचेलिष्यन् अचेलिष्यः अचेलिष्यतम् अचेलिष्यत अचेलिष्यम् अचेलिष्याव अचेलिष्याम। अग्रे भवति धातुः चाल विलसने इत्यस्ति। लटि चलति चलतः चलन्ति चलसि चलथः चलथ चलामि चलावः चलामः। लिटि चचाल चेलतुः एत्वाभ्यासलोपो स्मर्तव्यो। चचाल चेलतुः चेलुः चेलिथ चेलथुः चेला
चचाल चचल चेलिव चेलिम णलुत्तमो वा इत्यपि स्मर्तव्यम्। लुटि चलिता चलितारौ चलितारः चलितासि चलितास्थः चलितास्था चलितास्मि चलितास्वः चलितास्मः। लृटि चलिष्यति चलिष्यतः चलिष्यन्ति चलिष्यसि चलिष्यथः चलिष्यथ चलिष्यामि चलिष्यावः चलिष्यामः। लोटि चलतु चलतात् चलतां चलन्तु चल चलतात् चलतं चलत चलानि चलाव चलाम। लङि अचलत् अचलताम् अचलन् अचलः अचलतम् अचलत अचलम् अचलाव अचलाम। विधिलिङि चलेत् चलेतां चलेयुः चलेः चलेतं चलेत चलेयं चलेव चलेम। आशीलिङि चल्यात् चल्यास्तां चल्यासुः चल्याः चल्यास्तं चल्यास्त चल्यासं चल्यास्व चल्यास्म। लुङि अचालीत् प्रकृते अत एकहलमध्येनादेशादेर् नैव अतोहलादेर्लघो इत्यपि स्मर्तव्यम्। अचालीत् अचलीत् अचालिष्टाम् अचलिष्टाम् अचालिषुः अचलिषुः अचालीः अचलीः अचालिष्टम् अचलिष्टम् अचालिष्ट अचलिष्ट अचालिषम् अचलिषम् अचालिष्व अचलिष्व अचालिष्म अचलिष्म। लृङि अचलिष्यत् अचलिष्यताम् अचलिष्यन् अचलिष्यः अचलिष्यतम् अचलिष्यत अचलिष्यम् अचलिष्याव अचलिष्याम इति इमानि रूपाणि चलधातोः भवन्ति। इल स्वप्नक्षेपणयोः इति द्वयोः अर्थयोः अयं धातुः भवति। तत्र लिटि क्षन्तव्यं लटि इलति इलतः इलन्ति इलसि इलथः इलथ इलामि इलावः इलामः। लिटि इयेल इयेलतुः ईलुः इयेलिथ ईलथुः ईल इयेल ईलिव ईरिम। लुटि एलिता एलितारौ एलितारः एलितासि एलितास्थः एलितास्था एलितास्मि एलितास्वः एलितास्मः। ततः अग्रे भवति लकारः लृट् एलिष्यति एलिष्यतः एलिष्यन्ति एलिष्यसि एलिष्यथः एलिष्यथ एलिष्यामि एलिष्यावः एलिष्यामः। लोटि इलतु इलतात् इलताम् इलन्तु इल इलतात् इलतम् इलत इलानि इलाव इलाम। लङि तदेव आडजादीनाम् आटश्च इति स्मर्तव्यम्। ऐलत् ऐलताम् ऐलन् ऐलः ऐलतम् ऐलत ऐलम् ऐलाव ऐलाम। विधिलिङि इलेत् इलेताम् इलेयुः इलेः इलेतम् इलेत इलेयम् इलेव इलेम। आशीलिङि इल्यात् इल्यास्ताम् इल्यासुः इल्याः इल्यास्तम् इल्यास्त इल्यासम् इल्यास्व इल्यास्म। लुङि ऐलीत् ऐलिष्टाम् ऐलिषुः ऐलीः ऐलिष्टम् ऐलिष्ट ऐलिषम् ऐलिष्व ऐलिष्म। लृङि ऐलिष्यत् ऐलिष्यताम् ऐलिष्यन् ऐलिष्यः ऐलिष्यतम् ऐलिष्यत ऐलिष्यम् ऐलिष्याव ऐलिष्याम। सम्यक्। अग्रे धातुः भवति विल संवरणे दन्त्योष्ठ्यादिः इति कथयति। अस्तु संवरणार्थकस्य रूपाणि अस्य वदामः धातोः। तत्र लटि विलति विलतः विलन्ति विलसि विलथः विलथ विलामि विलावः विलामः। लिटि विवेल विविलतुः विविलुः विवेल विवेलिथ विविलथुः विविल विवेल विविलित विविलिम। लुटि वेलिता वेलितारौ वेलितारः वेलितासि वेलितास्थः वेलितास्थ वेलितास्मि वेलितास्वः वेलितास्मः। लृटि वेलिष्यति वेलिष्यतः वेलिष्यन्ति वेलिष्यसि वेलिष्यथः वेलिष्यथ वेलिष्यामि वेलिष्यावः वेलिष्यामः। लोटि विलतु विलतात् विलतां विलन्तु विलविलतात् विलतं विलतः विलानि विलाव विलाम। लङि अविलत् अविलताम् अविलन् अविलः अविलतम् अविलत अविलम् अविलाव अविलाम। विधिलिङि
विलेत् विलेतां विलेयुः विलेह विलेतं विलेत विलेयं विलेव विलेम आशीर्लिङ्गि विल्यात् विल्यास्तां विल्यासुः विल्याः विल्यास्तं विल्यास्त विल्यासं विल्यास्व विल्यास्म लुङि अवेलीत् अवेलिष्टाम् अवेलिषुः अवेलीः अवेलिष्टम् अवेलिष्ट अवेलिषम् अवेलिष्व अवेलिष्म लृङि अवेलिष्यत् अवेलिष्यताम् अवेलिष्यन् अवेलिष्यः अवेलिष्यतम् अवेलिष्यत अवेलिष्यम् अवेलिष्याव अवेलिष्याम। ततः अग्रे भवति धातुः बिल इति। तत्र लटि बिलति व्याख्यातः कथयति बिलभेदने नैव मूले उच्यते बिलभेदने ओष्ठ्यादिः अयं धातुः ओष्ठ्यादिः वर्तते। अस्तु आं तर्हि बिलति बिलतः बिलन्ति बिलसि बिलथः बिलथा बिलामि बिलावः बिलामः लिटि बिबेल बिबिलतुः बिबिलुः बिबेलिथ बिबिलथुः बिबिला बिबेल बिबिलिव बिबिलिम लुटि बेलिता बेलितारु बेलितारः बेलितासि बेलितास्थः बेलितास्थः बेलितास्मि बेलितास्वः बेलितास्मः लृटि बेलिष्यति बेलिष्यतः बेलिष्यन्ति बेलिष्यसि बेलिष्यथः बेलिष्यथः बेलिष्यामि बेलिष्यावः बेलिष्यामः लोटि बिलतु बिलतात् बिलतां बिलन्तु बिलबिलतात् बिलतं बिलत बिलानि बिलाव बिलाम लङि अबिलत् अबिलताम् अबिलन् अबिलः अबिलतम् अबिलता अबिलम् अबिलाव अबिलाम विधिलिङि बिलेत् बिलेतां बिलेयुः बिलेः बिलेतं बिलेत बिलेयं बिलेव बिलेम आशीर्लिङि बिल्यात् बिल्यास्तां बिल्यासुः बिल्याः बिल्यास्तं बिल्यास्त बिल्यासं बिल्यास्व बिल्यास्म लुङि अवेलीत् अवेलिष्टाम् अवेलिषुः अवेलीः अवेलिष्टम् अवेलिष्ट अवेलिषम् अवेलिष्व अवेलिष्म लृङि अवेलिष्यत् अवेलिष्यताम् अवेलिष्यन् अवेलिष्यः अवेलिष्यतम् अवेलिष्यत अवेलिष्यम् अवेलिष्याव अवेलिष्याम इति इमानि च रूपाणि अत्र भवन्ति। अग्रिमं धातुम् अत्र पश्यामः। णिलगहने गहनार्थकः अयं धातुः भवति। निलति निलतः निलन्ति निलसि निलथः निलथ निलामि निलावः निलामः अणोपदेशः भवति णोनः इत्यपि स्मर्तव्यम्। लिटि निने निनेल निनिलतुः निनिलुः निनेलिथ निनिलथुः निनिल निनेल निनिलिव निनिलिम लुटि नेलिता नेलितारु नेलितारः नेलितासि नेलितास्थः नेलितास्थ नेलितास्मि नेलितास्वः नेलितास्मः लृटि नेलिष्यति नेलिष्यतः नेलिष्यन्ति नेलिष्यसि नेलिष्यथः नेलिष्यथ नेलिष्यामि नेलिष्यावः नेलिष्यामः लोटि निलतु निलतात् निलतां निलन्तु निलनिलतात् निलतन् निलत निलानि निलाव निलाम लङि अनिलत् अनिलताम् अनिलन् अनिलः अनिलतम् अनिलता अनिलम् अनिलाव अनिलाम विधिलिङि निलेत् निलेतां निलेयुः निलेः निलेतन् निलेत निलेयं निलेव निलेम आशीर्लिङि निल्यात् निल्यास्तां निल्यासुः निल्याः निल्यास्तं निल्यास्त निल्यासं निल्यास्व निल्यास्म लुङि अनेलीत् अनेलिष्टाम् अनेलिषुः अनेलीः अनेलिष्टम् अनेलिष्ट अनेलिषम् अनेलिष्व अनेलिष्म लृङि अनेलिष्यत् अनेलिष्यताम् अनेलिष्यन् अनेलिष्यः अनेलिष्यतम् अनेलिष्यत अनेलिष्यम् अनेलिष्याव अनेलिष्याम इति इमानि रूपाणि भवन्ति। एवञ्च अद्यतनपाठम् अत्रैव उपसंहरामः। अग्रिमं धातुम् आदाय अग्रिमे पाठे उपस्थिताः भवामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हर्दिवम् तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः
एवञ्च तुदादिप्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवतु।